श्रीपुरुषसूक्तम् सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो भूत्वा अत्यधिष्ठद्दशाङ्गुलम् पुरुष एवेदगं सर्वम् यद्भूतं यश्च भव्यम् उतामृतत्वशेषानः यदन्नेनातिरोहते एतावानस्य महिमा अतोच्छायागोश्च पुरुषः पादोश्च विश्वाभूतानि त्रिपादस्य अमृतं दिवे त्रिपादोर्ध्वोदय पुरुषः पादोस्येह भवात्मनः ततो विश्वन्यक्रामत सहसनासने अभि तस्माद्विराडजायत विराजो अधिपुरुषः स जातो अश्चरिश्चत अस्त्याद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा इत्यज्ञमतन्वता वसन्तोऽस्यासीदाज्यम् ग्रीष्मयुग्मस्य रद्धविः सप्तास्यासन् परिथयः त्रिसप्तः समिधः कृताः देवा यज्ञं तन्वानाः अभद्रं पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्तां साध्यार्षयस्त्रये तस्माज्जज्ञाः सर्वतः संवृतं पुषदाज्यं वसोगुस्तागुश्चक्रे वाजिव्यानो आरण्यान् ग्राम्याश्च ये तस्माज्जज्ञाः सर्वतः अचः सामान्यजज्ञरे छन्दागुंसि जज्ञरे तस्मात् अजस्तस्मादजायत तस्मादस्वा अजायन्त एके चोभयादतः गावोह जज्ञरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यददुः कटिधा व्यकल्पयन् मुखं किमस्य कौ बाहु का भोरोपादागुच्येते ब्राह्मणो अस्य मुखमासीत् बाहुराजन्यः कृतः ऊरो तदस्य यद्वैश्यः पद्भ्यागुं सोद्रो अजायत चन्द्रमा मनसो जातः चक्षुःसोजो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्यासीदन्तरिक्षं श्रेष्णो जो समवर्तत पद्भ्यां भूमिर्दिशस्तोत्रात् धालोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन्यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् परिदस्य तस्रः तमेवं विद्वानमृतैः भवते नान्यपन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानः सजन्ते यत्र पूर्वे साध्या सन्ति देवाः अभ्यः सम्भूत पृथिव्यैरसाश्च विश्वकर्मणः समवर्तनाधि तस्य त्वष्टा विदधद्रूपमेते तत्पुरुषस्य विश्वमाजानमग्रे एनाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतैः भवते नान्यः पन्था विद्यते नाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति भेदसः यो देवेभ्यः आतपदे यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यत्त्वैवं ब्राह्मणो विजात् तस्य देवा असन्वसे ह्रीष्टरे लक्ष्मीश्च पत्नो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्विनो व्यात्तम् इष्टं मनिषाण अमुं मनिषाण सर्वं मनिषाण ॐ शान्तिः शान्तिः शान्तिः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो भूत्वा
अत्यधिष्टद्दशाङ्गुलम् पुरुष एवेदगुं सर्वम् यद्भूतं यस्तभव्यम् उतामृतत्वशेषानः यदन्नेनातिरोहते एतावानस्य महिमा अतो छायागोश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्य अमृतम् दिवे त्रिपादोर्ध्वोदय पुरुषः पादोऽस्येह भवात्मनः ततो विश्वन्यक्रामतो सहसनासने अभि तस्माद्विराडजायत विराजो अधिपूरुषः स जातो अश्चरिश्चत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तोऽस्यासीराज्यम् ग्रीष्मयुग्भः शरद्धविः सप्तास्यासन् परिथयः त्रिसप्तः समिधः कृताः देवा यज्ञम् तन्वानाः अभद्रम् पुरुषम् पशुम् तम् यज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा अयजन्त साध्यार्षयस्त्वये तस्माज्जज्ञाः सर्वतः संवृतम् पुषदाज्यम् वसो गुस्तागुश्चक्रे वाजिव्यानो आरण्यान् ग्राम्याश्च ये तस्माज्जज्ञाः सर्वतः अचः सामानि जज्ञरे छन्दागुंसि जज्ञरे तस्मात् अजस्तस्मादजायत तस्मादस्व अजायन्त एके चोभयादतः गावोह जज्ञरे तस्माज्जाता अजावयः यत्पुरुषम् व्यददुः कटिधाव्यकल्पयन् मुखम् किमस्य कौ बाहु का गोरोपादागुच्येते ब्राह्मणो अस्य मुखमासेत् बाहुराजन्यः कृतः